श्रीगणेशाय नमः। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्ये पीनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टा साधुदेवद्रुहा खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिर उवाच ध्याये सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदां द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकाशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगयुगं तु महोदरः नयने भालचन्द्रस्तु गजासत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्ध स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुषङ्घे उरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादौ गुल्फौ सदा अवतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तो अरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदा अवतु अनुक्तमपि यतस्थानं धूम्रकेतु सदा अवतु आमोदस्त्वग्रतः पातु प्रमोदा पृष्ठतो अवतु प्राच्यां रक्षुत बुद्धिः आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेतालाग् ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् श्रुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो अजादिकं पातु गजस्वानिकविकटो अवतु भोर्जपत्रे लिखत्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपति यस्तु वज्रसारस्तनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् द्रुतां मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपतेतत् दिनानामेकविंशतिं तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा बध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत् त्रिवारतः स राजसंवशं नीत्वा प्रगतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदां न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवशम्भवा। इति श्रीगणेशकवचं सम्पूर्णं। श्रीगणेशार्पणमस्तु। श्रीगणेशाय नमः। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्ये पीनाशयत्यहो अग्रे किं कर्म कर्तेति
न जाने मुनिसत्तमा दैत्यानानाविधा दुष्टा साधुदेवद्रुहा खलाः अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धमर्हसि। मुनिर उवाच ध्याये सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदां द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुं तुर्ये तु द्विभुजं श्रितांगरुचिरं सर्वार्थदं सर्वदा। विनायकाशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगयुगं तु महोदरः नयने भालचन्द्रस्तु गजासत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्ध स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिंगं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुषङ्घे उरु मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादौ गुल्फौ सदा अवतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तो अरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदा अवतु अनुक्तमपि यतस्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदा पृष्ठतो अवतु प्राच्यां रक्षुत बुद्धिसा आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेतालाग् ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् श्रुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो अजादिकं पातु गजस्वानिकविकटो अवतु भोर्जपत्रे लिखत्वेदं यः कंठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपति यस्तु वज्रसारस्तनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् द्रुताम् मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपतेदत् दिनानामेकविंशतिं तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा बध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रगतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदां न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवशम्भवा। श्री गणेशाय नमः। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्ये पीनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्यानानाविधा दुष्टा साधुदेवद्रुहा खलाः अतोऽस्य कंठे किंचित् त्वं रक्षार्थं बद्धमर्हसि। मुनिर उवाच ध्याये सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे
त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुं तुर्ये तु द्विभुजं श्रितांगरुचिरं सर्वार्थदं सर्वदा विनायकाशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगयुगं तु महोदरः नयने भालचन्द्रस्तु गजासत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्ध स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुषङ्घे उरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादौ गुल्फौ सदा अवतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तो अरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदा अवतु अनुक्तमपि यतस्थानं धूम्रकेतु सदा अवतु आमोदस्त्वग्रतः पातु प्रमोदा पृष्ठतो अवतु प्राच्यां रक्षुत बुद्धिः आग्नेयां सिद्धिदायकः दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेतालाग् ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो अजादिकं पातु गजस्वानिकविकटो अवतु भोर्जपत्रे लिखत्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपति यस्तु वज्रसारस्तनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् द्रुताम् मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपतेदत् दिनानामेकविंशतिं तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा बध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रगतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवशम्भवा। श्रीगणेशाय नमः। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्ये नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्यानानाविधा दुष्टा साधुदेवद्रुहा खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि। मुनिर उवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्तांगरागं विभुं तुर्ये तु द्विभुजं श्रितांगरुचिरं सर्वार्थदं सर्वदा विनायकाशिखां पातु
परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगयुगं तु महोदरः नयने भालचन्द्रस्तु गजासत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्ध स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुषङ्घे पुरो मङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादौ गुल्फौ सदा अवतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तो अरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदा अवतु अनुक्तमपि यतस्थानं धूम्रकेतु सदा अवतु आमोदस्त्वग्रतः पातु प्रमोदा पृष्ठतो अवतु प्राच्यां रक्षुत बुद्धिः आग्नेयां सिद्धिदायकः दक्षिणास्यां उमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेतालाग् ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् श्रुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो अजादिकं पातु गजस्वानिकविकटो अवतु भोर्जपत्रे लिखत्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपति यस्तु वज्रसारस्तनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयाद्द्रुतां मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपतेदत् दिनानामेकविंशतिं तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा बध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रगतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदां न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवशम्भवा श्रीगणेशाय नमः। गौरी उवाच एषोऽति चपलो दैत्यान् बाल्ये पीनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा दैत्यानानाविधा दुष्टा साधुदेवद्रुहा खलाः अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धमर्हसि मुनिर उवाच ध्यायेत् सिंहहतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकाशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भृगयुगं तु महोदरः नयने भालचन्द्रस्तु गजासत्तोष्ठपल्लवौ जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः
वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः श्रवणौ पाशपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः स्कन्धौ पातु गजस्कन्ध स्तनौ विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गणक्रीडो जानुषङ्घे उरुमङ्गलमूर्तिमान् एकदन्तो महाबुद्धि पादौ गुल्फौ सदा अवतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तो अरिनासनः सर्वाङ्गानि मयूरेशो विश्वव्यापी सदा अवतु अनुक्तमपि यतस्थानं धूम्रकेतु सदा अवतु आमोदस्त्वग्रतः पातु प्रमोदा पृष्ठतो अवतु प्राच्यां रक्षुत बुद्धिः आग्नेयां सिद्धिदायकः दक्षिणास्यां उमापुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्यात् वायव्यां गजकर्णकः कौबेर्यां निधिपः पायात् ईशान्यामीशनन्दनः दिवाभ्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नहृत् राक्षसासुरवेतालाग् ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहान् दारान् श्रुतान् सखीन् सर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलोऽजादिकं पातु गजस्वानिकविकटो अवतु भोर्जपत्रे लिखत्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारस्तनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् द्रुताम् मारणोच्चाटकाकर्षस्तम्भमोहनकर्मणि सप्तवारं जपतेतत् दिनानामेकविंशतिं तत्फलमाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा बध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसंवशं नीत्वा प्रगतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय तेनाथ माण्डव्याय महर्षये मह्यं सप्राह कृपया कवचं सर्वसिद्धिदां न देयं भक्तिहीनाय देयं श्रद्धावते शुभं यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवशम्भवा इति श्रीगणेशकवचं सम्पूर्णं श्रीगणेशार्पणमस्तु।